शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। अस्य श्री महागणपति सहस्रनाम स्तोत्रमाला मन्त्रस्य गणेश ऋषिः, महागणपति देवता, नानाविधानि छन्दांसि, हुमिति बीजं, तुङ्गमिति शक्तिः, स्वाहा शक्तिरिति कीलकम्। श्री महागणपति प्रसाद सिद्ध्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोदानन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुः लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनादो गणं जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घणासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः सकलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्थः सिन्धुः सलिलो पूषदन्तभित् उमाङ्ककेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः ददृश्य श्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तः हृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदसनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिस्त्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपज्ञः शम्भुहास्यभूः। शम्भुतेजः शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूः स्वध्वनि भवः। यज्ञकायो महानादो गिरिवर्षः सुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना कुकुप्श्रुतिः। ब्रह्माण्डकुम्भश्चित्वोमफालः सत्यशिरोरुरः। जगज्जन्मलयोन्मेष निमेषोऽज्ञर्कसोमदृक्। गिरीन्द्रैकरदो धर्मः धर्मिष्ठो नाम बृंहितः। ग्रहक्षदसनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलिको तारकानकः। भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्तयक्षगन्धर्व रक्षः किन्नरमानुषः। पृथ्वीकटिः सृष्टिलिङ्गः शैलो रुदक्रजानुकः। पाताळजङ्घे मुनिपत्कालाङ्गुष्ठः त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशाली वियत्केळिसुरोरुहः। सद्भक्तध्याननिगलो पूजावारिनिवारितः। प्रतापे काश्यपसुतो गणको विटपी बली। यशस्वी धार्मिकस्पोजा प्रमदः प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदः ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीः भोगदाभूषितासनः। सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नः सत्यानित्यवतंसितः। सविज्ञनाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपाष्णिकः। पीनजङ्गः श्लिष्टजानुः स्थूलो रूपोन्नमत्कटिः। निम्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदः तुङ्गदक्षदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः। सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरः साङ्घी बीजपूरगदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पासे धृतोत्पलः शाली मञ्जरे भृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान् मुग्धरायुधः। पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः। मातुलुङ्गधरो चूतकलिकाधृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्ग रतिकन्दर्प पश्चिमः। आमोदमोदजननः सप्रमोदप्रमोदनः। समेधितः समृद्धश्रेः बुद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्गृहे कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लतोपज्ञो सदोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारा मनोमोद महाशङ्खनिधिप्रभुः। नमत्वसुमती मौळी महापद्मनिधिप्रभुः।